ऋत्विग्विश्च यथा सर्वे यथा यज्ञो महीयते सर्वदेवानां भगवान् वेदपारगान् भगवान् पुत्रपौत्रां च दीर्घमायुरवाप्नुयात् वासुदेवो भगवान् वाराहो भगवान् नारसिंहो भगवान् वामनो भगवान् एष ब्रह्मवरानीति एष प्रणवः एष आत्मा गुरुपितः सर्वज्ञ सर्वदर्शि सर्वेश्वरेश्वर सर्वशक्तिसमर्थवान् स्वाधीनोऽन्तप्यनगरनिद्राभिक्रोधो निरवध्यो निरवधिष्ठो भगवान् श्रीरामः अद्भिः दीर्घमायुरस्तु सुमनसो भगवानीति पश्चिमत्तो कलशो स्वामिनः मुखसमृत्य शिवं पानीयं सोमनस्यमस्तु समनसो भगवान् श्रीरामः समनसो भगवान् नारायणः समनसो भगवान् नारसिंहः समनसो भगवान् वामनः अक्षतं च अरिष्टं च अक्षतमरोगं कुशलं भगवान् श्रीरामः अक्षतमरोगं कुशलं भगवान् वाराहः अक्षतमरोगं कुशलं भगवान् नारसिंहः अक्षतमरोगं कुशलं भगवान् वामनः अस्मिन् कामे येषां गणानां राज्ञामस्माकं कुशलं भगवान् श्रीरामः पुरुषावर्धतामिति पश्चिमोत्तो कलशोदकं पूर्वकलशे निक्षिप्य सत्योवर्धतामच्युतोवर्धताम् अनन्तोवर्धतां भगवान् श्रीरामो वर्धतां भगवान् वारोहो वर्धतां भगवान् नारसिंहो वर्धतां भगवान् वामनो वर्धतां भगवतः श्रीरामचन्द्रस्य माङ्गल्यायुरारोग्य धनधान्यानि एष गतिर्भगवान् श्रीरामः एष गतिर्भगवान् वाराहः एष गतिर्हरिर्भगवान् नारसिंहः एष गतिर्हरिर्भगवान् वामनः ॐ पुरुषप्रियतां सत्यप्रियतां चिदप्रियतां भगवान् श्रीरामप्रियतां भगवान् वाराहप्रियतां भगवान् नारसिंहप्रियतां भगवान् वाराहप्रियतां भगवतो हरिप्रियतां भगवतो श्रीप्रियतां लाङ्गल्यसुप्तयस्तु पश्चिमकलशोदकम् ईशान्यभागे निक्षिपेत् अनिरुद्धयुक्तये कर्मणस्तये